स्फटिके स्फाटिकं रूपं दर्पणे दर्पणो यथा तथात्मनि चिदकरम् आनन्दं सोऽहमित्युता स्फटिकदली स्फटिकदा ते ദർപ്പണ കെ പ്രതിഫലിപ്പമത്സ്യത ആത്മനലി ബ്രഹ്മാനന്ദവധൂ മിുഗുധു നന്ദമയത്മജ്ഞാന ഗോചരണു ആനന്ദമയനോരണു ൂതീതം ഹേ പുരുഷ ध्यायते चिन्मयमयम् हृदि तत्र यो भावः शृणु तत्कथयामि ते निराकारनागिर्प चिन्मयनो नित्यननो नित्यननु परं मनवनो ജി പരു പഠവനുഭവവീനഗി ദോപണു ദിക്കണു നിനഗിദോ പ്രേണു ദവി കണു അജോഹമരോഹം അനുനിധനോഹം അവി കാ श्चिदानन्द यणीयान् महता अहं यननुजीवनल आत्मनवनु आत्मनि वा जन्म जरामरणरहितनु भार्यावस्थेल अवगण स्वीकारवि अणो अपूर्वमपरं नित्यम् स्वयं ज्योतिर्निरामयम् विरजम् परमा ಪೂರ್ವಿಕರು ಅವನಿಗಿಲ್ಲ ಮುಂದೆ ಅಗಾರು ಇಲ್ಲ ದೀಪಿತಾನಾಗಿ ತೆ ಗದಿಂದ ಹೊಳೆಯುವ ಆಧಿ ವ್ಯಾಧಿಗಳಿ ರಹಿತವಾದ ರಜೋಗುಣರಹಿತವಾದ ಪರಮಾಕಾಶದಂತೆ ಸರ್ವವ್ಯಾಪಿಯು ನಿತ್ಯನವನು ಶಾಶ್ವತ ಶಾಶ್ವತನು ಆನಂದಾತ್ಮನವನು ಎನುತ ಆತ್ಮನ अरिव आत्मज्ञीयु अगोचरं तथा गम्यम् नामरूपविवर्जितम् निःशब्दम् तु विजानीयात् स्वभावा पार्वती आत्मनगोचरनुपदिरहितनद आत्मनगे नमरूपु सहजवा ब्रह्मनवनु शब्दरहितनगिरल युक्ति दृष्टिकल्पने निरुकदिव